Adam bum bum hum sum tam bum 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 mum bum hum hum sum sum tam tam bum bum cham cham chvim chim shvim shim त्रां त्रां त्रीं त्रीं द्रमे द्रमे नमोर्ते भगवते श्रीमते ॐ क्रीं क्रों मम पापं खण्डे खण्डे जहि जहि दह दह पच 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 ॐ नमो अरहं छं छ्वीं छ्वीं हं सं सं बं रः यः स क्षां क्षीं क्षुं क्षीं क्षीं शुं शुं शं शः श्रीं ह्रां ह्रीं ह्रूं ह्रैं ह्रैं ह्रूं ह्रौं ह्रं ह्रः द्रां द्रीं द्रामे द्रामे नमोर्ते भगवते श्रीमते ठ ठ अस्माकं श्रीरस्तु रतिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। एवमस्माकं कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणार्थं श्रीमद्भगवत् अर्हत् सर्वज्ञ परमेष्ठि परम पवित्राय नमो नमः। अस्माकं श्री शान्ति भट्टारक पाद पद्म प्रसाद सद्धर्म शिलायुरारोग्यैश्वर्याभिवृद्धिरस्तु। सद्धर्म संशिष्य परिशिष्य गौरव जी रजनी जी एवं नीरू जी के शीघ्र स्वास्थ्य लाभ हेतु सुमरा निवासिना सपरिवार एवं श्री श्रीमान अभिषेक जैन जी मवई निवासिना सपरिवार एवं श्री श्रीमान रविकांत जी हिमांशु जी रिंकी जी मंजू जी सविता जी ममता जी सुनीता जी एवं अभय दानम संयुक्त परिवार से एवं श्रीमान अशोक कुमार जैन जी एडवोकेट श्रीमती मीना जी अग्रणी वासिना सपरिवार एवं श्री श्रीमद प्रफुल्ल कुमार जैन जी श्रीमती उषा जैन जी राजन जी इंदौर निवासिना सपरिवार एवं श्री श्रीमान मिठाई लाल जी की छोटी सुपुत्री शिवानी जी के शीघ्र स्वास्थ्य लाभ हेतु एवं ज्ञान दानम गुरुकुल के समस्त छात्र छात्राएं व्याधिं घिनन्तु व्याधिं घिनन्तु व्याधिं घिनन्तु। श्री जिनाभिषेक पूजन प्रसादात् अस्माकं सेवकानां सर्वदोषोक्षोपीडविनाशनं भवतु। ॐ नमो नते भगवते प्रक्षिणाशेषदोषकल्प।